श्रीवाराह्यनुग्रहाष्टकम् ईश्वर उवाच मातर्जगद्रचननाटकसूत्रधार स्त्वद्रूपमाकलयितुं परमार्थतोऽयम् ईश्रोऽप्यमीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु बृणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेसलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संस्मृतिर्यं न नुनः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेया नन्दोदयात्समुदितः स्फुटरोमहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वामभ्यर्थयेऽर्धमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविधिकेशवमौलिरत्न रोचिश्चयोज्ज्वलितपादसरोजयुग्मे चैतो न तौ मम सदा प्रतिबिम्बिता त्वं भूया भवानि भवनासिनि भावये त्वां लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्धकरी त्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहर हरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्ता ये चिन्तयन्ति युवतीतनुमागलान्तां चक्रायुधां त्रिनयनां वरपोतृवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य माता अर्मोक्षोऽपि यस्य न सतो गणनामुपैति देवासुरोऽग्निपूजितपादपीठः कस्याः श्रियः स खलु भाजनतां न धत्ते किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानुवदर्चितायां किं दुर्भरं त्वयि सकृत्स्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम् इति श्रीवाराह्यनुग्रहाष्टकम्।